बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति ಸಮಹಾತ್ಮಾ ಸುದುರ್ಲಭಃ. ಅನೇಕ ಜನ್ಮಗಳ ಕೊನೆಯಲ್ಲಿ ಜ್ಞಾನಿಯು ಇಲ್ಲಿ ಕಾಣುವುದೆಲ್ಲವೂ ವಾಸುದೇವನೇ ಎಂದು ನನ್ನನ್ನು ಯಥಾರ್ಥವಾಗಿ ತಿಳಿಯುತ್ತಾನೆ. ಅಂತಹ ಮಹನೀಯನು ತೀರಾ ಅಪರೂಪ. At the end of many births, the man of wisdom takes refuge in me, realizing that Vasudeva is all that is. Rare indeed is that great soul. Bahunam janmanamante बहूनां जन्मनामन्ते बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते ज्ञानवान् मां प्रपद्यते ज्ञानवान् मां प्रपद्यते बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति वासुदेवः सर्वमिति वासुदेवः सर्वमिति समहात्मा सुदुर्लभः समहात्मा सुदुर्लभः समहात्मा सुदुर्लभः वासुदेवः सर्वमिति समहात्मा सुदुर्लभः वासुदेवः सर्वमिति समहात्मा सुदुर्लभः वासुदेवः सर्वमिति समहात्मा सुदुर्लभः बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति ಸಮಹಾತ್ಮ ಸುದುರ್ಲಭಃ. ಧನ್ಯವಾದ. ನಮಸ್ಕಾರ. ಶುಭವಾಗಲಿ.